ॐ श्री दुर्गा सप्तशती नवमोऽध्यायः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र मर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच। विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच। चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टोष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः। चिच्छेदास्ताञ्छरास्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो। निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमं। निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुरः। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवः। आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत्। आविध्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता। ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणो धैर्पातयत भूतले। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकां। स रथस्थस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभो नभः। तमायान्तं समालोक्य देवी शङ्खं वादयत् जाशब्दं चापि धनुषश्चकारातीव दुःसहम्। पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवदविधायिना। ततः सिंहो महानादैस्त्याजितेभ महामदैः पूरयामास गगनङ्गां तथैव दिशो दश। ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः। अट्टाट्टहासं शिवदूते चकारः तैः शब्दैरसुरास्त्रीषु शुम्भः कोपं परं ययो। दुरात्मंस्तिष्ठ तिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः। शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ती वह्निकूटाभा सा निरस्ता महोल्कया। सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिः स्वनो घोरो जितवान् वनीपते। शुम्भमुक्ताक्षरान् देवी शुम्भस्तत्प्रहिताक्षरान् चिच्छेद स्वशरैरुग्रैः शतशोथ सहस्रशः। ततः सा चण्डिका क्रुद्धा शूलेनाभिजघान तं स तदाभिहतो भूमौ मूर्छितो निपपातः। ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघान शरैर्देवीं कालीं केसरिणं तथा। पुनश्च कृत्वा बाहु। नामयुतं दनुजेश्वरः। चक्रायुधेन दितिजश्छादयामास चण्डिकां। ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी। चिच्छेद तानि चक्राणि स्वशरैः सायकांश्च तान्। ततो निशुम्भो वेगेन गदामादाय चण्डिकाम्। अभ्यधावत वै हन्तुं दैत्यसेनासमावृतः। तस्यापतत एवाशु गदां चिच्छेद चण्डिका। खड्गेन शितधारेण स च शूलं समाददे। शूलहस्तं समायान्तं निशुम्भममरार्दनम्। हृदि विव्याध शूलेन वेगाविद्धेन चण्डिका। भिन्नस्य तस्य शूलेन हृदयान्निःसृतोऽपरः। महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन्। तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः। शिरश्चिच्छेद खड्गेन ततोऽसावपतद्भुवि। ततः सिंहश्च खादोग्रं दंष्ट्राक्षुण्णशिरोधरान्। असुरांस्तांस्तथा काली शिवदूती तथा परान्। कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः। ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः। माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे। वाराहितुण्डघातेन केचिच्चूर्णीकृता भुवि। खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः। वज्रेण चेन्द्रीहस्ताग्रविमुक्तेन तथा परे। केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात्। भक्षिताश्चापरे काली शिवदूती मृगाधिपैः। ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। ॐ।